नमस्कारः। इदं संसत् टीवी। सम्प्रति अस्माकं चर्चां पश्यन्ताम्। प्रवस्तोता डॉक्टर प्रसून कुमार मिश्रोऽहम्। अद्य भवतः सम्मुखे डॉक्टर बलदेवानंद सागर महोदयः उपस्थितः। तेन सह एव साक्षात्कार भविष्यति। सर्वे जनाः पश्यन्ति इति। कः अस्ति डॉक्टर बलदेवानंद सागर? इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः बलदेवानंद सागरः। महोदय, बहु बहु स्वागतम् अत्र। धन्यवादाः। भवान् प्रथम दूरदर्शनस्य एंकर अस्ति। एवम्। आकाशवाण्याः अपि आरम्भकालतः 50 वर्षाणि अतीतानि। एवं। भवान् एव प्रवाचकरूपेण आसीत्। एवं। भवतः प्रथम अनुभवः कथम् अस्ति इति वदतु। डॉक्टर प्रसून कुमार मिश्र महोदयः अत्र भवता साधु पृष्टम्। अहं काश्यां संस्कृतं पठितवान्, व्याकरणम् इत्यादिकं। तदा न कदापि मया विचारितं वा अनुभूतं यत् एकदा अहं संस्कृतवार्ता प्रवाचकः भविष्यामि इति। काश्यामेव शास्त्रीपरीक्षाम् उत्तीर्य अहं दिल्लीम् आगतवान्। अत्र हिन्दूमहाविद्यालये अध्ययनं कुर्वन् आसं। तदा आकाशवाणीतः वार्ताप्रसारणम् आरब्धं। यथा भवता उक्तं 50 वर्षाणि व्यतीतानि इति कृत्वा विगते शताब्दे 74 उत्तर ऊनविंशशततमे वर्षे 1974 30 जून मासस्य 30तमे दिनाङ्के 1974 38 जून संस्कृतवार्ता प्रसारणम् आरब्धं। तदा वयं 4 जनाः आसन्। प्रथमा अस्माकं भगिनी श्रीमती विजयश्री कौशिकः, द्वितीयः पद्मश्री रवीन्द्रनाथ नागरः, तृतीयः बलदेवानंद सागरः, चतुर्थः श्री ऋषिकुमार शर्मा इति। अतएव प्रथमवारं यदा मया प्रसारणम् आरब्धं तदा औत्सुक्यम् आसीत् यत् आकाशवाणीतः प्रसारणं करणीयम् इति कृत्वा संस्कृतं सहजं सरलं शुद्धं स्यात् इति। यतोहि ततः पूर्वं मया आकाशवाणीतः अनेके कार्यक्रमाः प्रसारिताः। युवाणी इत्यतः कवितापाठः, वार्ता इत्यादिकं। परं संस्कृतभाषया सर्वं प्रसारणं करणीयम् इति कृत्वा अतीव अद्भुतः आनन्दः आसीत्। परम् एका भीतिः अपि आसीत् यत् काचिदपि अशुद्धिः न स्यात्। अशेषदेशे विश्वस्मिन् विश्वे अनेके संस्कृतपण्डिताः विद्वांसः ते यदि अशुद्धं श्रोष्यन्ति तदा ते कथयिष्यन्ति बलदेवानंद सागरः सम्यक् न जानाति संस्कृतमिति इति भीतिः आसीत्। परम् आनन्दसन्दोहः अपि आसीत्। आनन्दातिरेकः आसीत्। एवमेव। यदा आकाशवाणी तत्र गत्वा प्रथमवारं भवान् उक्तवन्तः इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः बलदेवानंद सागरः। अहं चिन्तयामि प्रसून महोदय यत् अनेके संस्कृतविद्वांसः काश्यां वर्तन्ते आसन् अपि। परं भगवतः विश्वनाथस्य कृपा, संस्कृतमातुः अनुग्रहः यत् अहम् एनम् अवसरं लब्धवान् इति। ततः परं तु यात्रा एषा आरब्धा। दूरदर्शनादपि प्रथमवारं वार्ताप्रसारणं कृतम्। अन्यदपि मीडिया, संस्कृत मीडिया विषये अपि पुस्तकानि लिखितानि, निबन्धाः लिखिताः इति। आकाशवाणी तु केवलं श्रवण मीडिया आसीत्। एवं। किन्तु यदा भवान् दूरदर्शने आगतः तस्मिन् समये तत्र सम्मुखे कैमरा, एवं साउण्ड् जनाः, एवं जनाः अपि यत्र कुत्रापि PCR जनाः तत्र सन्ति। ततः भवतः अनुभवः कथम् आसीत्? एतदपि सम्यक् पृष्टं यतोहि अत्र इतिवृत्तमस्ति, इतिहासः। यदा आकाशवाणीतः संस्कृतवार्ता प्रसारणम् आरब्धं 74 ऊनविंशतिशततमे वर्षे जून मासस्य 30तमे दिनाङ्के, तदा जनाः पूर्वं तु कथयन्ति स्म वार्ताप्रसारणं संस्कृतभाषायां कथं, संस्कृतभाषा तु प्राचीना, पंडितानां भाषा, शास्त्राणां भाषा, कस्यचित् वर्गविशेषस्य भाषा, एषा
केचित् कथयन्ति मृता भाषा इति। एषा तु अमृता, परं जनानां भ्रान्तिः आसीत्। परं शनैः शनैः अस्माभिः सर्वैः प्रयतितं यत् सरलभाषया यथा हिन्दीभाषायां वार्ताप्रसारणं भवति, आङ्ग्लभाषायां भवति वा अन्यस्यां क्षेत्रीयभाषायां गुजरातीभाषायां कन्नड तद्वत् संस्कृतभाषायामपि सरलं वार्ताप्रसारणं स्यात् इति। यतोहि कृषकाः, श्रमिकाः, युवानः, छात्राः, मातरः, भगिन्यः सर्वेपि अवगन्तुं शक्नुयुः इति। तर्हि शनैः शनैः संस्कृतवार्ताप्रसारणस्य आकाशवाणीतः याः वार्ताः प्रसार्यन्ते स्म तस्य लोकप्रियता वर्धिता। अत एव जनाः अपि संसदि अपि अनेके सांसदाः आग्रहम् एनम् उपस्थापितवन्तः प्रशासनस्य सम्मुखं यत् दूरदर्शनादपि संस्कृतप्रसारणं स्यात् इति, संस्कृतवार्ताप्रसारणं। परं शनैः शनैः यथा प्रशासनस्य गतिः अस्ति 20 वर्षाणाम् अनन्तरं 20 वर्षाणाम् इति 1994 वर्षे ऑगस्ट मासस्य 21 दिवसे इति 1994 ऑगस्ट 21 तस्मिन् दिने गुरुपूर्णिमा व्यासपूर्णिमा आसीत्। तस्मिन् दिने संस्कृतवार्ताप्रसारणं साप्ताहिकं संस्कृतवार्ताप्रसारणं दूरदर्शनात् आरब्धं। मध्याह्ने 1:45 परम् आकाशवाणीतः वार्ताप्रसारणस्य यथा अवसरः अस्माभिः लब्धः तद्वत् मदीयं सौभाग्यम् आसीत् यत् प्रथमः जगति अशेषजगति प्रथमः दृश्यमाध्यमस्य संस्कृतवार्ताप्रसारकः बलदेवानन्दसागरः इति। ईश्वरस्य अनुकम्पा, संस्कृतविद्यायाः अनुकम्पा। महान् कालिदासस्य वयं तुलना आदि किमपि न कुर्मः एवं, किन्तु यथा वदन्ति पुरा कवीनां गणना प्रसंगे कनिष्ठिकाधिष्ठित कालिदासः, किन्तु आधुनिककाले वयं वक्तुं शक्नुमः एवं आधुनिककाले प्रस्तोता प्रवाचकानां गणना प्रसंगे कनिष्ठिकाधिष्ठित बलदेवानन्दसागरः। मम गुरोः कृपा अस्माकं सद्गुरुः शाङ्कर परम्परायाम् अस्ति, श्री शिवोऽहं सागर महोदयः। तेषाम् अनुकम्पा यत् मया कथितं संस्कृतं पठनीयम् इति, अतएव तैः दीक्षां दत्वा उपनयनसंस्कारं कृत्वा काशीं प्रति अहं प्रेषितः। ततः परम् एषा यात्रा आरब्धा। 50 वर्षाणि व्यतीतानि। साम्प्रतं सुवर्णजयन्तीवर्षमस्ति आकाशवाण्याः वार्ताप्रसारणस्य इति। अतएव साम्प्रतं तु अनेके युवानः कार्यं कुर्वन्ति। स्वीय यूट्यूब् चैनल् अपि ते प्रचालयन्ति। संस्कृतभाषया अनेकविधान् कार्यक्रमान् तत्र स्थापयन्ति। त्रिवेन्द्रं, तिरुवनन्तपुरं, ततः जनम टीवी अस्ति, तत् दूरदर्शनं दृश्यवाहिनी अपि संस्कृतभाषया वार्ताप्रसारणं करोति। आकाशवाण्याः अन्यानि अपि क्षेत्रीयकेन्द्राणि सन्ति, तेपि संस्कृतभाषायां वार्ताः अपि च चर्चाम् अपि च नाटकानि इत्यादि प्रसारयन्ति। साम्प्रतं तु अनुकूलः परिवेशः। तस्मिन् समये यदा प्रथमवारं संस्कृतवार्ताः आगताः एवम् अनन्तरम् इदानीम् अपि एकः कालखण्डः अस्ति एवं तस्मिन् समये संस्कृतजनानां स्थितिः कीदृशमासीत्? संस्कृतविषये भवान् जानाति यथा मया पूर्वम् उक्तं कीदृशा स्थितिः आसीत्? एवं काचित् तादृशी भ्रान्ति आङ्ग्लजनैः प्रसारिता अस्ति यत् एषा ब्राह्मणानां भाषा, एषा पण्डितानां भाषा, वर्गविशेषस्य भाषा, केवलं शास्त्राणां भाषा इत्यादिकं तत्सर्वम् अलिकम् अस्ति। यतोहि सर्वोच्चन्यायालयस्य सेवानिवृत्तः न्यायाधीशः डॉक्टर मार्कण्डेय काटजू महोदया, भवन्तः सर्वेपि जानन्ति। तेषाम् एकः आलेखः अस्ति अन्तर्जालमध्ये स्थापितः, संस्कृत एंड मॉडर्न साइंसेस और साइंसेस इन संस्कृत। तत्र तै आङ्ग्लभाषायाम् अपि अस्ति, हिन्दीभाषायाम् अपि अस्ति अयम् आलेखः। तै तत्र सप्रमाणं सन्दर्भपुरस्सरम् एतत् सिद्धीकृतं प्रमाणीकृतं यत् केवलं कर्मकाण्डविषयकं साहित्यं संस्कृतवाङ्मये केवलं 6 वा 7% अस्ति। अन्यत् सर्वं 94% वा 95% साहित्यं विज्ञानविषयकम् अस्ति।
ज्योतिषम, आयुर्वेदः, भूशास्त्रम, भूगर्भशास्त्रम, रसायनशास्त्रम सर्वाणि अपि भौतिकविज्ञानानि संस्कृतवाङ्मये वर्तन्ते। रसायनशास्त्रं, हाँ एवं, यत् कीमियाशास्त्रं वदन्ति, केमिस्ट्री वा भवति, विमानशास्त्रम् एवं, हाँ सर्वमपि। अत एव आङ्ग्लजने यत् प्रसारितं यत् एतत् सर्वं गोपनीयं वा जनेषु भ्रान्तिः उत्पादनीया, भारते किमपि नास्ति वा संस्कृतभाषायां किमपि तादृशं साहित्यं पश्यन्तु नास्ति। सर्वे कथं भ्रान्ति निवारणं कुर्वन्ति महोदयः। अग्रे महोदय वदन्तु, बहु उत्तमम्। एवमेवं, यतोहि स्वाधीनता प्राप्तेः अनन्तरमपि प्रयासा विहिता, परं तन्निष्ठा प्रयासा नैव सञ्जाता। भवन्तः पश्यन्तु यत् स्वाधीनता प्राप्तेः अनन्तरं प्रायेण 24 वा 25 वर्षाणाम् अनन्तरं संस्कृतवार्ताप्रसारणम् आरब्धं। केचन कार्यक्रमाः तु प्रसार्यन्ते स्म, निर्मीयन्ते स्म, परम् आकाशवाणीतः वार्ताप्रसारणम् अद्भुतः प्रयोगः आसीत्। अनन्तरं दूरदर्शनात् वार्ताप्रसारणं, साम्प्रतं तु वार्तावली अस्ति, अपि च अनेके कार्यक्रमाः प्रसार्यन्ते। अनेकाः संस्था यथा संस्कृतभारती, संस्कृतभारत्या एतत् सिद्धीकृतं यत् सरलं संस्कृतं, मानकं संस्कृतं केन प्रकारेण भाषणीयं, लेखनीयं, प्रसारणीयं, पठनीयम् इत्यादिकम्। अतएव तैः एतत् आन्दोलनरूपेण एतत् आरब्धं। साम्प्रतं तु लघु लघु छात्राः, बालकाः संस्कृतं वदन्ति। अनेके ग्रामाः सन्ति भारते साम्प्रतं यत्र संस्कृतमेव भाष्यते। यथा हिंदी भाषां वयं वदामः, आङ्ग्लभाषां वदामः वा गुजरातीं वा कन्नड भाषां वदामः, तद्वत् संस्कृतभाषया अपि वक्तुं शक्यते। केवलम् अभ्यासः, आत्मविश्वासः। पूर्वं संसदि चैनल् मध्ये मम प्रथम संस्कृतकार्यक्रमः एवं योगदर्शनम् इति सम्पूर्ण डाक्युमेण्ट्री आसीत्। एवं अग्रे मन्त्रयोगेन संस्कृतं। तस्मिन् समये किञ्चित् सम्भ्रमः अभवत् यत् किं भविष्यति, जनाः पश्यन्ति वा न पश्यन्ति, किन्तु बहु जनाः दृष्टवन्तः। एवमेवं सराहनीयः इति जनाः वदन्ति स्म। अत एव संस्कृतम् इदानीम् आन्दोलनरूपेण एव प्रचलति इति भवतः विचारः कः? एवं पूर्वमपि अस्माभिः यत्किमपि प्रसार्यते तद्विषये गाण्डीवं वाराणस्यां वार्तापत्रमस्ति साप्ताहिकं, साम्प्रतमपि प्रचलति। सुधर्मा मैसूरुतः प्रकाश्यते दिनपत्रमस्ति। एवमेव शारदा पत्रिका अस्ति, पुणेतः प्रकाश्यते। संस्कृत भवितव्यं साप्ताहिकी पत्रिका अस्ति। तत्र सर्वत्र जनैः विद्वद्भिः लिख्यते स्म। किं लिख्यते यत् एतद् वार्ता प्रसारं तत्र विशेषता, अपि च अशुद्धयः सन्ति, ता अशुद्धयः अपि तैः विद्वद्भिः लिख्यते स्म। यत् केन प्रकारेण वाक्यनिर्माणं स्यात्, तत्र शुद्धिः स्यात्, क्रियारूपं स्यात्, विभक्तिरूपं स्यात् इत्यादिकं। परम् अस्माभिः केवलम् एतत् करणीयं, शिक्षणीयम्, अग्रे सरणीयम् इति विनिश्चित्य व्रतमिव अस्माभिः एतत् स्वीकृतं यत् एतत् करणीयमस्ति। अत एव शनैः शनैः विद्वद्भिरपि एतत् प्रशस्यते, अपि च ते कथ्यते सम्यक् प्रसारणं, सर्वे जनाः अपि अवगन्तुं शक्नुवन्ति। अपि च अस्माभिः नवीनाः शब्दाः अपि विरचिताः। नवीना शब्द इति यथा मेट्रो रेल यानमस्ति, मेट्रो रेल याने स्मार्ट कार्ड प्रयुज्यते। स्मार्ट कार्ड तत्र गमनागमने सौविध्यं भवति, तत्र सर्वं धनराशि इत्यादिकं। तर्हि तदर्थम् अस्माभिः उक्तं स्मृतिपुटकं, स्मृतिपुटं मेमोरी अस्ति इति कृत्वा स्मार्ट कार्ड। तो स्मार्ट पत्रं, स्मृतेः इदं स्मार्तं, स्मार्ट पत्रं स्मार्ट कार्ड। एवमेव सीसीटीवी कैमेरा है ना, क्लोज सर्किट कैमेरा या सीसीटीवी कैमेरा, क्लोज सर्किट टेलीविजन कैमेरा इति। तदर्थं पूर्वम् अस्माभिः उक्तं किं करणीयम् एतदर्थं संस्कृतभाषया, यतोहि नवीना शब्दाः आगच्छन्ति स्म प्रतिदिनं, टेक्नोलॉजी विषयकाः अपि च भौतिकशास्त्रविषयकाः। अत एव अस्माभिः पूर्वं तु उक्तं यत् छायाङ्ककः, गुप्त गोपनीय छायाङ्ककः, परम् अनन्तरं प्रयोगकरणेन अस्माभिः शब्दः परमार्थेन प्रतिष्ठापितः निगूढ़ छायांककः, सीसीटीवी कैमेरा निगूढ़ छायांककः। अतएव अनेके नूतनाः शब्दाः अस्माभिः निर्मिताः। ईश्वरकृपया अस्माभिः तत्विषये कार्यं कृतम्। अनन्तरं संस्कृतपत्रकारिता इतिवृत्तम् आधुनिकस्वरूपम् इति एकं पुस्तकमपि, पुस्तकस्य निर्माणस्य सौभाग्यं मया प्राप्तम्। एतादृक् सर्वं संस्कृतपत्रकारिता विषये अस्माभिः प्रयासः कृतः। तत्सर्वं विद्वद्भिः वीक्ष्य
अष्टादशोत्तरद्विसहस्रतमे वर्षे बलदेवानन्दसागरः राष्ट्रपतेः पुरस्कारार्थं वृतः। दर्शकानाम् एकवारं वदामि अहं, शृण्वन्तु सर्वे, राष्ट्रपति पुरस्कार लब्धः संस्कृतपत्रकारिता क्षेत्रे राष्ट्रपति पुरस्कार लब्धः एषः महोदयः इदानीं वदिष्यति यत् संस्कृतपत्रकारितायाः भविष्यः कः। एवं पूर्वं तु किञ्चित् इतिवृत्तं वदामि प्रसून महोदय। अस्तु। यथा आङ्ग्लभाषाया जर्नलिजम्, हिस्ट्री ऑफ जर्नलिजम् अस्ति, हिंदी भाषाया इतिवृत्तम् अस्ति, इतिहासः अस्ति, तद्वत् संस्कृतभाषायाः पत्रकारितायाः इतिहासः 57-उत्तर-100-वर्षीयः अस्ति। 157 इयर्स्, 57-उत्तर-100-वर्षीयः। यतोहि 1800-तमे वर्षे, 68-तमे वर्षे, 1800-तमे शतके एवं 68-तमे वर्षे एवं पत्रिका एका आरब्धा वाराणसीतः। ओहो। पण्डितपत्रिका इति अपि उच्यते, तस्य नाम इति वर्तते। तदनन्तरम् अनेकाः पत्रिका शनैः विद्यार्थी संस्कृतपत्रिका आरब्धा पूर्वं 57-उत्तर-100-वर्षेभ्यः पूर्वं। परम् आधुनिककाले साम्प्रतम् अनेकानि दैनिकवार्तापत्राणि सन्ति संस्कृतभाषायां। सत्यमेव। यथा अस्माकं संस्कृतभारत्याः मासिकी पत्रिका अस्ति संभाषण सन्देशः, बहु लोकप्रियः, अतितरां लोकप्रियः। जनाः पठन्ति, छात्राः पठन्ति, सर्वे तत्र स्वीय लेखान् प्रेषयन्ति, विविधं साहित्यं तत्र प्रकाश्यते। अत एव साप्ताहिक्याः, पाक्षिक्याः, मासिक्याः पत्रिका साम्प्रतम् अनेका, प्रायेण 150 इति 150 पत्रिकाः, विविधा पत्रिका संस्कृतभाषायां साम्प्रतं प्रकाश्यन्ते। अत एव संस्कृतपत्रकारिताया एतत् इतिवृत्तं। साम्प्रतं यथा इन्फॉर्मेशन टेक्नोलॉजी, सूचना प्रौद्योगिकी अतितरां प्रसृता अस्ति। सर्वेपि जनाः मोबाइल फोनस्य, दूरभाषस्य प्रयोगं कुर्वन्ति, तत्र स्वीय सन्देशान् प्रेषयन्ति। वाट्साप्, एक्स् इति, ट्विटर् इत्यत्र, इन्स्टाग्राम् इत्यत्र। तत्रापि साम्प्रतं युवानः संस्कृतस्य प्रयोगं कुर्वन्ति, स्वीय सन्देशान् संस्कृतभाषया प्रेषयन्ति, स्वीय गीतानि, स्वीय कविता, स्वीय नाटकादिकं, लघुलेखान् इत्यादि सर्व प्रसारयन्ति। अतएव संस्कृत एषा अस्ति संस्कृतपत्रकारिता। दर्शकजनान् एकवारं वदतु यत् मन की बात कार्यक्रमः प्रधानमन्त्रिणः अस्ति, तत्र संस्कृत प्रमुख बलदेवानंद सागरस्य भूमिका कीदृशं? साधु पृष्ठम्। अयमपि अन्यतमः प्रकल्पः अस्ति मम जीवनस्य, यत् मन की बात इति प्रधानमन्त्री महोदयस्य अतितरां लोकप्रियकार्यक्रमः। तेन माध्यमेन सः सर्वत्र सर्वैः सह सम्भाषणं करोति, संवादं करोति, स्वीय भावान् प्रकटयति, विचारान् तत्र प्रकाशयति। आरम्भे यदा मन की बात इति कार्यक्रमः आरब्धः, तर्हि मन्ये 10 वा 12 वा भाषासु प्रसार्यते स्म अनुद्य। परम् अनन्तरं जनैः कथितं संस्कृतभाषया कथं न मन की बात प्रसार्यते इति। अत एव मन्ये वर्षत्रयस्य अनन्तरं मई मासात् 17-उत्तर-200-वर्षात् संस्कृतभाषायामपि मन की बात इति प्रसारणम् आरब्धं। तर्हि एतदपि मम सौभाग्यं, यदि ये अधिकारिणः आसन् तैः चितम्, अहं चितः यत् संस्कृत मन की बात इत्यस्य कृते भाषान्तरणम् अपि च प्रसारणं बलदेवानन्दसागरः कुर्यादिति। अत एव तत्र अनेके नूतनाः शब्दाः, अपि च शैली प्रधानमन्त्रिणा तादृशी, सरलभाषया मन की बात इत्यस्य भाषान्तरणं स्यात् इति कृत्वा मया अवसरः लब्धः। आरम्भे मया एकाकी न कृतम्, असम्भवम् आसीत्, अतीव कठिनम् आसीत्। यतोहि तत्र आलेखः केवलं 24 होरावधौ वा 10 होरावधौ पूर्वमेव लभ्यते। शीघ्रं कृत्वा तस्य रेकॉर्डिंग, ध्वन्यङ्कनमपि करणीयं, तत्र सर्वमपि शुद्धं स्यात् इत्यादिकं। नूतना शब्दाः तत्र अवलोकनीयाः, सन्दर्भनीयाः इति। अत एव मन की बात इत्यत्रापि समाह्वानं, चैलेंज आसीत्, तत् मया स्वीकृतम्। ईश्वरकृपया भगवत्याः कामाख्यायाः
दुर्गायाः मातुः अस्तु, कृपया सत्यमेव, एतत् सर्वं सत्यमेव, सत्यमेव सहजं वा? साम्प्रतं सत्यमेव। सञ्जातं। साम्प्रतं तु अस्माकं वृन्दम् अस्ति चतुर्णां पञ्चानां जनानां। संस्कृतः एव दत्तवान् संस्कृतः एव दत्तवान् संख्यापद्धति एव संख्यापद्धतिं स्वीकृत्य चन्द्रयान एवं मङ्गलयान एवं अमेरिका गच्छति, रूस् देशः अपि तत्र गच्छति, एवं भारतः अपि तत्र गतः, एवं यत्र कोऽपि न गतः तत् सर्वं किन्तु सैन्स् टेक्नालजि सम्बन्धी यत्किमपि अस्माकं दर्शकान् एकवारं प्रेषयतु। अत एव प्रधानमन्त्रिणः अयं प्रयासः अस्माकं संस्कृतज्ञानां संस्कृतानुरागिणां संस्कृतछात्राणां कृते अनुकूलं परिवेशं जनयति इति। अत एव एषा भ्रान्तिः साम्प्रतम् अपगता यत् एषा क्लिष्टा भाषा पण्डितानां भाषा इत्यादिकं। साम्प्रतं विज्ञानविषये वदामि, यथा भवता पृष्टं संख्याविषये। विज्ञानानि तु अस्माकं पार्श्वे पूर्वमपि आसन्, परम् आङ्ग्लजनैः यैः वयं 200 वर्षं यावत् वा 250 वर्षं यावत् शासिताः, आङ्ग्लभाषा अस्मत्सु आरोपिता अस्ति। यः आङ्ग्लभाषां जानाति स एव बुद्धिमान्, स एव शिक्षितः, स एव विद्वान् इति एषापि भ्रान्तिः अस्ति। अत एव अस्माकं भारतीयज्ञानपरम्परायाः यानि विज्ञानानि सन्ति तेषां प्रचारः न्यूनः सञ्जातः। अत एव जनाः न जानन्ति स्म। तेषां नेरेटिव् अस्ति, एवं नेरेटिव् एकः स्थापितम् आसीत्, इदानीं शनैः शनैः तत् सर्वं नेरेटिव् भग्नः जातः, अपगतः। साम्प्रतं जनाः विश्वसन्ति यत् एतत्सु अस्माकं पार्श्वे अस्ति। यथा न्यूटन्स् लॉ आफ् अस्ति, ग्रेविटेशन्, गुरुत्वाकर्षणस्य अस्माकं पार्श्वे अस्ति पूर्वं, परं तैः प्रसारितं यत् न्यूटन् इत्यनेन अयं भवतु, विज्ञानमस्ति, तैरपि किञ्चित् चिन्तितं, परम् अस्माकं पार्श्वे तु पूर्वमेव अस्ति। सत्यं तद्वत् संख्याविषयेपि गणितविषयेपि भवान् ज्योतिषविषयं स्वीकरोतु, तत्र फलितम् अपि च गणितमिति द्विधा ज्योतिषशास्त्रं। तत्र 100 वर्षाणाम् अनन्तरं कदा चन्द्रग्रहणं वा सूर्यग्रहणं भविष्यति तत् स्पष्टं भवति अस्माकं गणितानुसारेण। एतदस्ति विज्ञानम्। अत एव अपि च आयुर्वेदः, अपि च अष्टाङ्गयोगः, एतत् सर्वम् एतद्विषयं न मया किञ्चित् कथनीयं, सर्वे जनाः साम्प्रतं जानन्ति। अत एव विज्ञानानि सन्ति, परं तेषां विज्ञानानां पठनस्य पाठनस्य अध्यापनस्य परम्परा विलुप्ता वा अल्पीभूता। अत एव एषा भ्रान्तिः प्रसृता। परन्तु साम्प्रतं तु एतत् तमोनिवारणं भवति, अत एव जनाः पठन्ति साम्प्रतं। संस्कृतस्य इदानीम् एकं वातावरणं तु अभवत्, एवम् अनुकूलवातावरणम्, अनुकूलं सरल मानक संस्कृत द्वारा जनाः शीघ्ररूपेण संस्कृतं पठन्ति। एवम् अस्तु, तर्हि व्यावहारिकसंस्कृते वेदस्य महात्म्यः क्या? साधु, बहु साधु पृष्टं भवद्भिः। संस्कृतं द्विधा इति वदन्ति विद्वांसाः, वैदिकसंस्कृतं, लौकिकसंस्कृतं। यद्यपि एकमेव अस्ति, संस्कृतशब्दस्य अर्थः भवान् जानाति, सुपरिष्कृतं, परिमार्जितं, शुद्धीकृतं तत् संस्कृतं। कृतं सम् उपसर्ग इति, संस्कृतं रिफाइन्ड, परिष्कृतं रूपं भाषायाः। यतो हि वैदिकी भाषा तत्र गूढा अपि अस्ति, अपि च तत्र अनेके मन्त्रा ऋषिभिः साक्षात्कृता, तेषां गहनः अर्थः अस्ति, रहस्यमयः अर्थः भवति इति कृत्वा ये वेदभाष्यकाराः तैः तत्सर्वं यथा निरुक्तम् अस्ति, यास्कमुनिना कृतं, अनेके विद्वद्भिः अपि भाष्यं कृतं, तत्र सरलार्थः प्रकटीकृतः। परं तदपि ये शिक्षिताः सन्ति, ये जनाः अभ्यासं कुर्वन्ति तेषां कृते तत् सरलं। परं ये सामान्यजनाः सन्ति, ये न पठन्ति, केवलं शृण्वन्ति, तस्यापि फलम् अस्ति। वेदमन्त्राणाम् उच्चारणेन रचनात्मकः परिवेशः भवति, शक्तिः ऊर्जा समुद्भवति, ध्वनिना ऊर्जा भवति इति भवान् जानाति। अत एव वेदमन्त्राणाम् उच्चारणं भवति, यथा हरिः ओम् गणानं त्वा गणपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे। यदा सहस्रशः शतशः वैदिकाः सम्भूय उच्चारणं कुर्वन्ति तर्हि
तत्र रचनात्मकं किमपि परिवर्तनम् ऊर्जा जातं भवति। अयम् अनुभवः सर्वे जानन्ति स्तोत्रपाठेन वेदमन्त्राणां तत्र माहात्म्यं न वदामि, वैज्ञानिकप्रभावः अस्ति। अस्तु। वैज्ञानिकाः अपि स्वीकुर्वन्ति, सत्यमेव। सौण्ड् टेक्नोक्रेट् ध्वनिविशेषज्ञाः अपि स्वीकुर्वन्ति। अत एव वैदिकं साहित्यं तत्तु सर्वैः आदरेण तत्र सम्मानेन स्वीकुर्वन्ति, परं लौकिकं संस्कृतं यथा अहं वदामि, यथा भवान् वदति जनाः शृण्वन्ति, तत् लौकिकं संस्कृतं, यथा व्यावहारिकं संस्कृतं। व्यवहारिकसंस्कृतं सत्यमेव। तत्र यथा अहं गुजराती भाषां वदामि वा कन्नड भाषां वदामि वा मलयालं वदामि वा तद्वत् संस्कृतभाषा अपि वक्तव्यमस्ति इति। यतोहि एकम् उदाहरणं ददामि। बांग्ला भाषायां भालो अच्छे, अच्छा है, इट इज गुड, एतदर्थं कथयन्ति भद्रम् अस्ति इति वयं वदामः, भालो अच्छे। संस्कृत भाषायां भद्रम् अस्ति, भालो भद्रम्। एवमेव गुजराती जना यदा गरबा भवति, दोहा इत्यादिकं, तदा उत्साहवर्धनार्थं ते कथयन्ति भले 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 इत्यादिकं। भले भले इति भद्रम् अस्ति। तद्वत् पञ्जाबी भाषायां यथा भांगड़ा भवति, तद्वत् भांगड़ायां ते वदन्ति वल्ले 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 इति भद्रं भद्रम् इत्यस्य अपभ्रंशरूपम् अस्ति। अद्भुतम् अद्भुतम्। एवं सर्वासुपि भारतीयभाषासु एवमेव ध्वनेः अनुकूलं शब्दाः केन प्रकारेण विनिर्मिताः सन्ति, अपभ्रष्टाः सन्ति, तत्सर्वम् अध्ययनस्य विषयः। अत एव यथा भवता उक्तं यत् संस्कृतभाषायाः लौकिकस्वरूपम् अस्माभिः स्वीकरणीयम्। अनेके जनाः सन्ति, अहं जानामि, ते संस्कृतं नैव जानन्ति, परं गीतापाठं कुर्वन्ति, स्तोत्राणां पाठं कुर्वन्ति। दक्षिणभारतेषु तु सर्वेपि प्रायेण संस्कृतस्तोत्राणि, अशेषभारते विश्वस्मिन् विश्वे स्तोत्रपाठ संस्कृतमस्ति। यथा भगवतः भाष्यकारस्य आदिशङ्करस्य सौन्दर्यलहरी अस्ति, सरला भाषा, सहजा भाषा, मधुरा भाषा, कर्णप्रिया भाषा, काव्यं तादृशमस्ति। अत एव तत्र किञ्चित् अस्ति रचनात्मकम्, ऊर्जान्वितं, शक्तियुतम्। अत एव लौकिकसंस्कृतस्य महत्त्वं। परम् एकम् अपरं तथ्यं वदामि। तर्हि किं प्रश्नः भवति, तर्हि किं ये कबीरदासः, तुलसीदासः, सूरदासः, तुकारामः, गुरुनानक इत्यादिकं ये महात्मनः सन्ति, तेषामपि वाणी अस्ति, भजनानि सन्ति, तर्हि तत्र प्रभावः न्यूनः नैव, तत्रापि प्रभावः। परं संस्कृतभाषया उच्यते चेत् तत्र वैज्ञानिकी पद्धतिः अस्ति इति कृत्वा तत्र तादृशं सारल्यं। यथा कबीरदासस्य दोहा अस्ति, माया मरीन मनमरा मरमर गए शरीर, आशा तृष्णा ना मरी कह गए दास कबीर, मरने से सब जग डरा मेरो मन आनंद, कब मिली हूँ कब भेटी हूँ पूर्ण परमानंद। स एव संदेशः, यः संदेशः उपनिषत्सु वर्तते, स एव संदेशः महात्माभिः सर्वे दीयते। सा प्राकृतभाषा, जनभाषा, तस्याः भाषायापि महत्त्वम् अस्ति। परं संस्कृतभाषा उच्यते, श्रव्यते, कथ्यते, तदा किं भवति, अतितरां प्रभावः भवति, वैज्ञानिकप्रभावः भवति इति वक्तुं शक्यते। ज्ञानस्य आगारः अस्ति संस्कृते एवं, किन्तु प्रचारस्य प्रसारस्य योजना कर्तुं जनाः आवश्यकाः। एवं तदर्थं तथैव व्यासमहोदयः अपि, महाव्यासः एवं, सः एव उक्तवान् सर्वं लिखितं मया, किन्तु कः अग्रे नेष्यति ब्रह्मणः एकवारं वदतु। ये उक्तवन्तः गणेशं स्वीकृत्य एतत् आरम्भ करोतु। अत एव प्रचार प्रसारस्य आवश्यकता अस्ति। भवतः पुस्तकद्वयम् अत्र अस्ति, कथं कीदृशं, कः प्रेरितवान्, कथं लिखितं? वदामि। मया तु पूर्वमपि पुस्तकानि, बहूनि पुस्तकानि, निबन्धाः लिखिताः, पुस्तकानि लिखितानि। विगते वर्षे केन्द्रीय साहित्य अकादमी इति वर्तते, तत्पक्षतः एकं पुस्तकं प्रकाशितमस्ति, देवानाम् उपत्यका। देवानाम् उपत्यका इति मूल गुजराती भाषायाम् अस्ति। आचार्यः प्रोफेसर् भोलाभाई पटेल इत्यनेन विरचितं, गुजराती भाषायां यात्रा संस्मरणं वर्तते। तत्पुस्तकं केन्द्रीय साहित्य अकादम्या पुरस्कृतम्। अहं च तत्र आचार्यः राधावल्लभ त्रिपाठी महोदय यदा संस्कृत कार्यक्रमाध्यक्षः आसन्, तदा ते उक्तं भवान् गुजराती भाषां जानाति, अस्य संस्कृत अनुवादं करोतु। सः संस्कृत अनुवादः विगते वर्षे
केन्द्रीयसाहित्य अकादम्या प्रकाशितः एकं पुस्तकम्। अपरं पुस्तकम् अस्ति लाचित् बर्फुकन्, वीरहृदयः लाचित् बर्फुकन्। लाचित् बर्फुकनः नार्थ ईस्ट इति पूर्वोत्तरभारते तैः निर्णीतं यत् आङ्ग्लभाषायां द ब्रेव् हार्ट् लाचित् बर्फुकन् अरूप् महोदयेन लिखितमस्ति आङ्ग्लभाषायां। तस्य विविधासु भारतीयभाषासु प्रकाशनं स्यात् इति। तर्हि तस्य कृते संस्कृतभाषान्तरणकार्यं मह्यं समर्पितं तैः। भवान् अत्र आगतवान्, भवतः बहु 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 धन्यवादः। धन्यवादः। अहमपि सर्वेभ्यः दर्शकेभ्यः अपि च संस्कृतानुरागिभ्यः धन्यवादान् समर्पयामि। धन्यवादः। मया सह महोदयः आसीत् डॉक्टर बलदेवानंद सागरः। अद्य कार्यक्रमे एतावदेव। अग्रे पुनर्मिलामः। सर्वेषां नमस्कारः। संसद टीवी के और भी प्रोग्राम्स देखने के लिए सब्सक्राइब करें हमारा YouTube चैनल और हाँ, इन्हें लाइक और शेयर करना ना भूलें।